इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना स्वीय द्विदिवसीयाधिकारिक यात्रायाः अन्तर्गतं मॉरिशस देशस्य प्रधानमन्त्रिणा नवीन रामगुलामेन सह प्रतिनिधिस्तरीय वार्ता कृता। अस्मिन् अवधौ भारत मॉरिशस देशयोः मध्ये 8 सन्धिज्ञापनपत्रेषु हस्ताक्षराणि जातानि। राष्ट्रपतिः द्रौपदी मुर्मुः पञ्जाब विश्वविद्यालयस्य 270तमस्य दीक्षान्त समारोहं सम्बोधितवती। सहैव देशस्य समावेशी स्थायि विकासाय समाजस्य वञ्चितवर्गाणाम् उत्थानाय च बलं प्रदत्तवती। पाकिस्तानदेशे बलूच लिबरेशन आर्मी इत्यस्य आतंकिभिः रेलयानस्य अपहरणात् परं सुरक्षासैनिकाः 50,000-तः अधिकान् बन्धकान् रक्षितवन्तः। अपि च जम्मूकश्मीरे 25,200तमवर्षस्य खेलो इण्डिया शीतकालीन क्रीडायाः द्वितीयचरणस्य अद्य समापनं भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य मॉरिशस देशस्य चैम्पनी मार्क्स इत्यत्र आयोजिते मॉरिशस देशस्य राष्ट्रिय दिवसस्य समारोहे मुख्यातिथिरूपेण भागं गृहीतवान्। समारोहावधौ मॉरिशस देशस्य राष्ट्रपतिः धर्मवीर गोखुलः भारत मॉरिशस सहभागितायां श्रीमोदिनः उत्कृष्ट योगदानाय तस्मै ग्रैंड कमांडर ऑफ द ऑर्डर ऑफ द स्टार तथा च की ऑफ द इंडियन ओशन इत्येताभ्याम् उपाधिभ्यां सम्मानितवान्। प्रधानमन्त्री मोदी प्रथमः भारतीयः अस्ति यः मॉरिशस देशस्य सर्वोच्चं नागरिक पुरस्कारं प्राप्तवान्। मॉरिशस देशस्य राष्ट्रिय दिवसोत्सव पथसञ्चलने भारतीय नौसेनायाः दलमेकमपि भागम् अगृह्णात्। प्रधानमन्त्रिणा नरेन्द्रमोदिना स्वीय द्विदिवसीयाधिकारिक यात्रायाः अन्तर्गतं मॉरिशस देशस्य प्रधानमन्त्रिणा नवीन रामगुलामेन सह प्रतिनिधिस्तरीय वार्ता कृता। यात्रायाः द्वितीये दिवसे भारत मॉरिशस देशयोः मध्ये अनेकेषु सन्धिपत्रेषु हस्ताक्षराणि कृतानि। उपवेशनावधौ स्थानीय मुद्रा समाधान व्यवस्था, ऋण सौविध्य सन्धयः, राजनयिकेभ्यः प्रशिक्षण कार्यक्रमः, श्वेत नौवहन सूचना आदान प्रदानं, वित्तीयापराधानां प्रतिरोधः, सूक्ष्म लघु मध्यमोद्योग क्षेत्रे सहयोगः, सुशासनार्थं सार्वजनिकाधिकाराणां प्रशिक्षणम् इत्यादिषु सम्बद्ध विषयेषु 8 MOU इति सन्धिज्ञापनपत्राणां तथा च सन्धीनाम् आदानप्रदानं सञ्जातम्। एकस्मिन् संयुक्त वार्ताहर सम्मेलने स्वीय वक्तव्ये प्रधानमन्त्री भारतस्य क्षेत्रीय कार्यनीतौ मॉरिशस देशस्य महत्त्वं प्रकाशितवान्, यस्मिन् वैश्विक दक्षिणक्षेत्रे, हिन्दमहासागरे, अफ्रीका महाद्वीपे च मॉरिशस देशस्य महत्वपूर्ण भूमिकायै बलं प्रदत्तम्। अस्मिन् अवसरे असौ क्षेत्रीय स्थिरतां समृद्धिं च प्रति भारतस्य प्रतिबद्धतायाः विषये अवदत्। सः अवदत् यत् उभौ देशौ न केवलं हिन्दमहासागरेण अपितु परम्परया, संस्कृत्या च सम्बद्धौ स्तः। भारत और मॉरिशस का संबंध हमारी साझी सांस्कृतिक परंपराओं और मूल्यों से भी जुड़ा है। हम आर्थिक और सामाजिक प्रगति की राह पर एक दूसरे के साथी हैं। प्राकृतिक आपदा हो या कोविड विपदा, हमने हमेशा एक दूसरे का साथ दिया है। रक्षा हो या शिक्षा, स्वास्थ्य हो या स्पेस, हम हर क्षेत्र में कंधे से कंधा मिलाकर चल रहे हैं। एकस्य नूतनोपक्रमस्य अनावरणं कुर्वन् श्रीमोदी अघोषयत् यत् वैश्विक दक्षिणाय अस्माकं दृष्टिः भविष्यति। महासागर सुरक्षा तथा च सर्वेषु क्षेत्रेषु विकासाय परस्पर समग्र प्रगतिः। अस्य अन्तर्गतं विकासाय व्यापारः, सतत विकासाय क्षमता निर्माणं, सहभागी भविष्याय परस्पर सुरक्षा च सम्मिलिताः भविष्यन्ति। घोषणैषा मॉरिशस देशेन सह भारतस्य दीर्घकालीन सम्बन्धाय, क्षेत्रीय सहयोगाय, विकासाय च व्यापक दृष्टेः पुष्टिं करोति। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य अवदत् यत् भारत मॉरिशस देशाभ्यां स्वसहभागित्वम् उन्नत रणनीतिक सहभागिस्तरं प्रति वर्धयितुं निर्णयः कृतः।
सामाजिक संचार पटले एकस्मिन् सन्देशे प्रधानमन्त्रिणा कथितं यत् मॉरिशस देशस्य राष्ट्रिय दिवसस्य विशेषावसरे मॉरिशस देशस्य स्वीय समकक्षीयेण नवीन चन्द्ररामगुलामेन सह मेलनस्य अवसरः प्राप्तः। श्री मोदी अवदत् यत् उपवेशने उभयपक्षाभ्यां भारत मॉरिशस सम्बन्धानां सम्पूर्ण विषयेषु चर्चा जाता। असौ अवदत् यत् आधारभूत संरचना, आवासः, आंकिकीय प्रौद्योगिकी, स्वास्थ्यं च इत्यादिषु क्षेत्रेषु सहयोगस्य मार्गाणाम् अन्वेषणम् अपि जातम्। मॉरिशस देशस्य सर्वोच्चं राष्ट्रिय पुरस्कारं प्राप्ते सति प्रधानमन्त्री आभारं प्रकटितवान्। असौ एनं पुरस्कारं भारतस्य 40,000 कोटि जनानां कृते उभय देशयोः मध्ये युगानुयुगे मैत्रीं प्रति च समर्पितवान्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य ऐतिहासिक दाण्डी मार्च इत्यस्मिन् भागं गृहीतेभ्यः सर्वेभ्यः महाजनेभ्यः श्रद्धाञ्जलिः समर्पिता। एकस्मिन् सामाजिकान्तर्जालीय सन्देशे श्री मोदी अवदत् यत् महात्मा गान्धिनः नेतृत्वे यात्रया आत्मनिर्भरतायाः, स्वातन्त्र्यस्य च कृते राष्ट्रव्यापी आन्दोलनस्य अग्निः प्रज्वलितम्। प्रधानमन्त्रिणा उक्तं यत् दाण्डी यात्रान्दोलने भागं गृहीतानां सर्वेषां साहसत्यागयोः, सत्याहिंसयोः च प्रतिबद्धता जनान् निरन्तरं प्रेरयति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपति पदासीनया द्रौपदी मुर्मू वर्यया अद्य देशस्य समावेशि स्थायि विकासाय, समाजस्य वंचितवर्गाणाम् उत्थानाय च बलं प्रदत्तवती। चण्डीगढस्य पञ्जाब विश्वविद्यालयस्य 270तमस्य दीक्षान्त समारोहस्य अध्यक्षा द्रौपदी मुर्मुः अवदत् यत् छात्रेषु संवेदनशीलता, राष्ट्रप्रेमभावना च भवितुमर्हति। छात्राणाम् अभिनन्दनं कृत्वा सा प्रोक्तवती यत् छात्राः सकारात्मक मानसिकतां धारयन्तु, उदयमान प्रौद्योगिकीभिः परिचिताः भवेयुः, येन भविष्ये समाह्वानान् सम्मुखीकर्तुं सज्जाः भवन्तु। सा विश्वविद्यालयस्य उपलब्धीनां प्रशंसाम् अकरोत्। ये जरूरी है कि हर विद्यार्थी के पास चुनौतियों का सामना करने के लिए पॉजिटिव माइंडसेट और एडवांस्ड स्किल सेट है और इमर्जिंग टेक्नोलॉजी की जानकारी और उनका सदुपयोग करने की क्षमता को अर्जित और निरंतर विकसित करने की जज्बा हो, आपकी सफलता के लिए आवश्यक हो। केन्द्रीय जलशक्ति मंत्री CR पाटिलः अद्य एकीकृत प्रौद्योगिकी चलित दृष्टेः माध्यमेन गंगा नदीं स्वच्छतरम् अधिकस्थायीं च कर्तुं प्रशासनस्य प्रतिबद्धतायाः पुष्टिं कृतवान्। नवदिल्ल्यां गंगा संरक्षण विषये सशक्त कार्यदलस्य 14थोपवेशनस्य अध्यक्षतां कुर्वन् श्री पाटिलः परियोजनानां समयबद्ध निष्पादनस्य, सुदृढ प्रदूषण नियन्त्रणोपायानाम् अन्तामन्त्रालय समन्वयस्य च संवर्धनाय आवश्यकतायै बलं दत्तवान्। अस्मिन् सत्रे विभिन्न मन्त्रालयानां, राज्य प्रशासनानां च प्रमुखाः हितधारकाः एकत्रिताः आसन्। केन्द्रीय जलशक्ति राज्यमन्त्रिणा राजभूषण चौधरी इत्यनेनापि सम्मेलने भागः गृहीतः। दिल्ल्यारक्षि बलम् अवैध बांग्लादेशीय प्रवासिनां विरुद्धम् अभियानं प्रचालयति। दक्षिण पूर्व दिल्ल्यां, दक्षिण दिल्ल्यां च एकस्याभियानस्यावधौ आरक्षिबलेन अवैधरूपेण देशे प्रविष्टाः 1200तोऽप्यधिकाः बांग्लादेशीय नागरिकाः निगडिताः। पाकिस्तान देशे बलूच लिबरेशन आर्मी इत्यस्य आतंकिभिः बलूचिस्तानस्य कच्छी जनपदे 400तोऽप्यधिकान् यात्रिणः वहन्तीं रेलयानस्य अपहरणादनन्तरं सुरक्षासैनिकाः 50,100तोऽप्यधिकान् बन्धकान् रक्षितवन्तः। सुरक्षाभियाने साम्प्रतं यावत् जाफर एक्सप्रेस रेलयानस्य अपहरणे संलग्नाः 27 आतंकवादिनः मृत्युमुपगताः। बारामूला जनपदस्य गुलमर्गे 25,200तमवर्षस्य खेलो इंडिया शीतकालीन क्रीडायाः द्वितीयचरणस्य अद्य समापनं भविष्यति। क्रीडायाः प्रथमं चरणं लद्दाख नगरे जनवरी मासे आयोजितम् इति वार्ताः।